वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युस्तन्नमामि गजाननम् विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। मान्याः उपस्थिताः शोधच्छात्राः नानाशास्त्रेषु कृतश्रमाः करिष्यमाणश्रमाश्च आदरणीयाः अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य गंगानाथ झा परिसरस्य निदेशक महाभागाः अन्ये च समुपस्थिताः विद्वांसः भवद्भ्यः सर्वेभ्योऽपि मत्पक्षतः हार्दिकं स्वागतं व्याहरामि। अद्य मया प्रस्तोष्यमाणः विषयः भवति भावना इति विषयः, यश्च मीमांसाशास्त्रे अत्यन्तं महत्त्वपूर्णश्च भवति। तं विषयं यद्यपि महांसः भवति विषयः, तथापि यथाकालं यथाशक्ति संगृह्य तं विषयम् उपस्थापयितुं प्रयत्नं करिष्यामि। भावना इति मीमांसाशास्त्रे द्वितीयाध्याये उपस्थितः अयं विषयः। विषयस्य अयम् उपक्रमः महर्षिणा जैमिनि महर्षिणा प्रणीतायां द्वादशलक्षण्यां द्वितीयाध्यायः कर्मभेदाध्यायः इति प्रसिद्धः। एकैकः विषयः एकैकस्मिन् अध्याये प्रतिपादितः धर्म विषय निरूपणार्थं। तत्र प्रथमाध्याये अलौकिकानि अष्टौ प्रमाणानि निरूप्य धर्मस्य, द्वितीयाध्याये प्रमेयभूतस्य धर्मस्य भेदं निरूपयति शब्दान्तरादिभिः षड्भिः प्रमाणैः। तत्र आरम्भे एव द्वितीयाध्यायस्य यजेत स्वर्गकामः सोमेन यजेत, शौर्यं चरुं निरूपेत ब्रह्मवर्चसकामः इत्यादीनि वाक्यानि स्वीकृत्य विषयोऽयम् आरब्धः। सोमेन यजेत इति वाक्यं यदा स्वीकृत्य यदि आलोच्यते, सोमः अनेन वाक्येन विधीयते वा उत यागः विधीयते वा इति संशयः। यतोहि अयम् उत्पत्तिविधिः इति कथ्यते। अस्माभिः पूर्वं किञ्चित् उत्पत्तिविधि स्वरूपं दृष्टमस्ति। कर्मस्वरूपमात्रबोधको विधिः उत्पत्तिविधिः इति। तर्हि अनेन वाक्येन किं विधीयते? अनेन वाक्येन किं यागः विधीयते वा उत सोमः विधीयते वा इति महान्तं विषयम् उपन्यस्य महता प्रबन्धेन सोमविशिष्टयागः विधीयते, सोमविशिष्टयागः फलोद्देशेन विधीयते इति निर्णयः कृतः।
तर्हि यागः फलोद्देशेन विधीयते इति प्रस्तुतम्। तस्याम् अर्थात भावनायां फलोद्देशेन यागः विधीयते चेत् यागस्य करणत्वेन अन्वयः वक्तव्यः। धात्वर्थस्य यागस्य करणत्वेन अन्वयः वक्तव्यः। यागेन इष्टं भावयेदिति। यदा यजेत, जुहोति, पचति, ददाति इत्यादीनि पदानि श्रूयन्ते तदानीं तत्र के अंशाः सन्ति, तैस्तैः अंशैः के अर्थाः प्रतिपाद्यन्ते, तेषां परस्पर अन्वयार्थः कः, अन्वयबोधः कः इति विचारस्तु प्रसंगात् उपस्थितः भवति। यदा धात्वर्थस्य करणत्वेन अन्वयः स्वीक्रियते यजेत इत्यादिषु, तत्र कुत्र करणत्वेन इति जिज्ञासायां भावनायां धात्वर्थस्य करणत्वेन अन्वयः इति वाक्यार्थः पर्यवसितो भवति। तदानीम् इयं शङ्का भवति, धात्वर्थस्य करणत्वेन अन्वयः उत सोमस्य करणत्वेन अन्वयः इति संदेहे सति यागेन इष्टं भावयेत् इति यदा उच्यते अस्माभिः, तदानीं तृतीया तत्र कल्पनीया भवति। यजेत इत्यत्र तु तृतीया न श्रूयते, सोमेन इत्यत्र तु तृतीया श्रूयते। तृतीयायाः करणत्वं तु व्याकरणस्मृत्या अनुगृहीतं भवति, सिद्धमस्ति। यजेत इत्यत्र तृतीयां कल्पयित्वा पश्चात् कल्पितायाः तस्याः तृतीयायाः करणत्वं वक्तव्यं, यच्च गुरुभूतं भवति। तस्मात् सिद्धः यः तृतीयार्थः सोमेन इति तृतीयया अभिधीयमानः तस्यैव करणत्वम्। अतः सोमस्यैव भावनायां करणत्वं भवतु इति पूर्वपक्षी प्रत्यवतिष्ठते। तत्र भावार्थाः कर्मशब्दाः तेभ्यः क्रिया प्रतीयेत, एषः ह्यर्थो विधीयते इति सूत्रेण भावार्थाधिकरणम् इति प्रसिद्धम् इदम् अधिकरणम् आरभ्यते। चतुर्भिः सूत्रैः इदम् अधिकरणं ग्रथितं भवति। महान्तः विचाराः तत्र प्रतिपादिताः। भावना मुख्य विशेष्यक शाब्दबोधश्च मीमांसकैः अंगीकृतः। तादृशी भावना यस्याः मुख्य विशेषत्वं मीमांसायां प्रतिपाद्यते, तस्याः भावनायाः स्वरूपं कथं, सा भावना कथम् अस्माभिः ज्ञातुं शक्यते, भावनावाचकं पदं किं भवति, तस्यां धात्वर्थस्य करणत्वेन अन्वयः कथम् उपपादयितुं शक्यते, सोमेन इति साक्षात् श्रूयमाणायाः तृतीयायाः परित्यागे का युक्तिः, अश्रूयमाणायाः तृतीयायाः स्वीकारे का उपपत्तिः इति विचाराः प्रसंगात् तत्र विवेचिताः। भावना मुख्य विशेष्यक शाब्द निरूपणावसरे अन्ये बहवः पक्षाश्च तत्र अनूदिताः। मीमांसा सिद्धान्तानुसारेण ते प्रत्याख्याताः, स्वसिद्धान्तश्च स्थापितः। इदानीम् अस्माभिः शाब्दबोधविचारः पश्चात् सति समये निरूप्यते, परन्तु पूर्वं भावनायाः स्वरूपं, तस्याः भेदाः, उदाहरणं, लक्षणसमन्वयः इति
इमे विषयाः सम्प्रति अस्माभिः सङ्कल्पिताः। तान् विषयान् उपस्थापयितुम् अभिलषामि। आरम्भे एव अस्माभिः इदं तु ज्ञातम्, इदं शास्त्रं धर्मनिरूपणार्थं प्रवृत्तम् इति, धर्माख्यं विषयं वक्तुं मीमांसायाः प्रयोजनम् इति श्लोकवार्तिके भट्टपादैः प्रतिज्ञातम्। तदनु वेदेन प्रयोजनमुद्दिश्य विधीयमानो अर्थः धर्मः इति धर्मस्य लक्षणमपि तत्र आविष्कृतं, यथा यागादिः इति उदाहरणं च प्रदर्शितम्। सः यागादिः वेदेन प्रयोजनमुद्दिश्य विहितः अर्थश्च भवति इति लक्षणस्य समन्वयस्तु घटते। तस्य उदाहरणार्थं यजेत स्वर्गकामः इति वेदवाक्यमेव स्वीक्रियते। यजेत स्वर्गकामः इत्यत्र यजेत इति एकं पदं, स्वर्गकामः इति अपरं पदम्। यश्च स्वर्गं कामयते सह यागं कुर्यात् इत्यर्थः तेन वाक्येन सामान्यतः अवगम्यते। स्वर्गकामी यागं कुर्यात् इति। सः यागः धर्मलक्षणलक्ष्यः इत्यपि च सिद्धम्। परन्तु वेदेन प्रयोजनमुद्दिश्य विधीयते इति कथम् अवगन्तव्यम्? तस्य विधित्वं कथं प्रतिपादनीयम् इति अस्माभिः सम्प्रति आलोचनीयम्। स्वर्गोद्देशेन साधनत्वेन अयं यागः विधीयते इति अस्माभिः इदं वाक्यम् आश्रित्य विचारः इदानीं कर्तव्यः। स्वर्गकामः इत्यत्र तु यश्च स्वर्गकामी, इदम् एकं वाक्यम्। एतादृशानि बहूनि वाक्यानि भवन्ति कमिपदघटितानि, तानि सर्वाण्यपि अत्र ग्राह्यानि भवितुमर्हन्ति। परन्तु प्रसिद्धम् इदं वाक्यं स्वीकृत्य मया विचारः अत्र प्रस्तूयते। स्वर्गकामः इत्यत्र कस्यापि सन्देहः न भवति। यजेत इत्यत्र अस्ति महान् विचारः। यजेत इति इदं तिङन्तं पदम्, इदमपि प्रसिद्धमेव भवति। तिङन्तं पदम् इत्यत्र संशयः कस्यापि नास्ति। तस्य पदस्य निष्पत्तिः कथं, स्वरूपं कथं निष्पन्नम् इति विचार्यमाणे प्रकृतिभागः प्रत्ययभागः इति अत्र भागद्वयम् अस्माभिः अवलोक्यते। यजि धातुः तप् प्रत्ययश्च इति। अयं लिङ्लकारः इत्यपि च अस्माभिः ज्ञायते। तर्हि प्रकृतिप्रत्ययविभागः यदा क्रियते तयोः अर्थः अपि ज्ञातव्यः भवति। यजि धातुः इति प्रकृतिभागः यच्च प्रातिपदिकम् इति कथ्यते, तत् प्रत्ययः इति अपरः भागः। यजि धात्वर्थः कः इति कस्यापि सन्देहः न भवति, स्पष्टः अर्थः। यजि धात्वर्थः यागः इति। तत्प्रत्ययः यदा अस्माभिः अवलोक्यते, विचार्यते, तदानीं तत्र बहवः अंशाः, बहवः इत्यस्य अनेके अंशाः तत्र अस्माभिः ज्ञायन्ते। वस्तुतः एकमेव तत्र त इति अक्षरं वर्तते।
परंतु मीमांसकैः शक्तं पदं शक्यः अर्थः इति स्वीक्रियते इति हेतोः यजेत इत्यत्र अस्ति अंशद्वयम् आख्यातत्व यजेत इत्यत्र अस्ति अंशद्वयम् यजि धातुः प्रत्ययश्च प्रत्ययेपि अस्ति अंशद्वयम् आख्यातत्वं लिङ्त्वं च इति तत् प्रत्ययस्य पदम् इति व्यवहारः क्रियते। सुप्तिगन्तं पदम् इति तु अत्यन्तं प्रसिद्धं यद्विना प्रयोगः कर्तुं न शक्यते। न केवलं प्रकृतिः प्रयोक्तव्या नापि प्रत्ययः इति नियमस्तु सर्वैः आद्रियते, परन्तु त इत्यत्रापि पदम् इति व्यवहारस्तु अस्ति। एवं प्रत्ययार्थः यदा अस्माभिः अत्र विविच्यते प्रत्ययेपि अस्ति अंशद्वयम्, प्रत्ययेपि अस्ति अंशद्वयम्, तच्च अंशद्वयम् आख्यातत्वं लिङ्त्वं च इति कथ्यते। वस्तुतः त इति एकमेव पदम् अवलोक्यते, स्वरूपं तु एकमेव, परन्तु धर्माः तत्र अनेके धर्माः अवलोक्यन्ते, प्रतीयन्ते। आख्यातत्वं लिङ्त्वं च इति तत्र विद्यमानः धर्मः एकः आख्यातत्वरूपधर्मः, अपरः लिङ्त्वरूपधर्मः। प्रत्येपि अस्ति अंशद्वयम् आख्यातत्वं लिङ्त्वं च इति। यदा आख्यातत्वं लिङ्त्वम् इति अस्माभिः धर्मद्वयम् अवलोक्यते, तेषां स्वरूपम् अथवा ताभ्याम् अंशाभ्यां किं वा उच्यते, किमर्थं तेषां धर्मद्वयस्य स्वीकारः, कः वाक्यार्थः इति यदा विचार्यते तदानीम् आख्यातत्वलिङ्त्वाभ्यां भावना एव उच्यते इति मीमांसकानां समयः सिद्धान्तः। एवकारस्य अस्ति महत्त्वं, तत्तु अग्रे ग्रन्थेषु एवकारस्य महत्त्वं किमिति प्रदर्श्यते, परन्तु सम्प्रति आख्यातत्वलिङ्त्वाभ्यां भावनैव उच्यते इति ग्रन्थकारः प्रतिजानाति। तर्हि केन अंशेन किम् अभिधीयते इति वक्तव्यम्। आख्यातत्वं लिङ्त्वम् इति यदा अंशद्वयं ताभ्यां किं प्रतीयते, किं बोध्यते इति विचारस्तु कर्तव्यः। तत्र तिङन्तं सर्वमपि आख्यातान्तम् इति व्यवह्रियते। तिङन्तपदानि यानि भवन्ति आख्यातान्तपदानि इति तानि कथ्यन्ते। गच्छति, पठति, लिखति इत्यादिषु क्रियापदेषु सर्वत्रापि प्रत्ययभागः सर्वोऽपि प्रायः आख्यातपदेन व्यवह्रियते। अतः इदम् आख्यातत्वं दशलकार साधारणम् इति कथ्यते। यदा लट्लकारः स्वीक्रियते, गच्छति इति लट्लकारः, तत्र लट्त्वमपि अस्ति, आख्यातत्वमपि अस्ति। गच्छेदिति यथा लिङ्लकारः स्वीक्रियते, तत्र लिङ्त्वमपि अस्ति एवं आख्यातत्वमपि अस्ति। तस्मात् आख्यातत्वं व्यापको धर्मः, लट्त्व लिङ्त्वादिकं तु व्याप्यो धर्मः इति कृत्वा दशलकार साधारणं भवति आख्यातत्वम्। दशसु लकारेषु विद्यमानः सामान्यः धर्मः आख्यातत्वरूपधर्मः इति कृत्वा
सः व्यापको भवति, सः धर्मः त इति प्रत्यये आख्यातत्वांशेन उच्यते। अयं लिङ्लकारः, तस्मात् लिङ्क्तुमपि अनेन अभिधीयते। तर्हि लिङ्क्तुं कस्मिन् अर्थे प्रयुज्यते? अत्र कः अर्थः स्वीकर्तव्यः? आख्यातत्वेन अभिधीयमाना आर्थी भावना स्वीक्रियते वा उत लिङ्त्वेन अभिधीयमाना शाब्दी भावना इति तस्य व्यापारविशेषस्य अविधानं भवति, सा ग्राह्या वा इति विचार्यमाणे अन्वयवेलायां तस्य स्पष्टता भविष्यति। सम्प्रति एताभ्याम् उभाभ्यामप्यंशाभ्यां भावना अभिधीयते इति मीमांसकाः वर्णयन्ति। यजेत इत्यत्र अस्ति यजि धातुः तत् प्रत्ययः, प्रत्ययेपि अस्ति अंशद्वयम् आख्यातत्वं लिङ्त्वं च। आख्यातत्वलिङ्त्वाभ्यां भावना एव उच्यते। इदमपि अत्र अवश्यम् अवधेयमस्ति। आख्यातत्वलिङ्त्वाभ्यां भावना एव उच्यते इति यदा उच्यते, आख्यातत्वलिङ्त्वाभ्याम् एका एव भावना अभिधीयते इति न। उभाभ्यामपि आख्यातत्वलिङ्त्वाभ्याम् इत्युक्ते आख्यातत्वेन लिङ्त्वेन च इत्यर्थः। आख्यातत्वलिङ्त्वाभ्यां भावना इत्यनेन एका एव भावना उभाभ्यामपि अभिधीयते इति न। यद् धर्मद्वयं वर्तते, धर्मद्वयेन द्वे भावने उच्येते इत्यर्थः। तेन आख्यातत्वेन अंशेन अर्थी भावना अभिधीयते, लिङ्त्वेन अंशेन शाब्दी भावना अभिधीयते इत्यर्थः। तर्हि का नाम भावना इति सम्प्रति विवेचनीयः बिन्दुः। भवितुर्भवनानुकूलः भावकव्यापारविशेषः भावना इति भावनायाः लक्षणम्। इदं लक्षणं भावना सामान्यस्य। इदं लक्षणं द्वयोरपि भावनयोः उपपादयितुं शक्यते इति कृत्वा भावना सामान्यलक्षणम्। भवितुर्भवनानुकूलः भावकव्यापारविशेषः। अत्र भवितुः इत्यनेन भूधातुः उत्पत्त्यर्थको ग्राह्यः। भवितुः इति भविता इत्यस्य भवितुः उत्पद्यमानस्य अग्रे जायते इत्यर्थः। यदग्रे जायते तस्य भवनानुकूलः तदनुकूलः भावयितुः अथवा भावकव्यापारविशेषः भावना। एकः भावकः भवति, इदम् अग्रे जायतामिति सः तादृश भवनानुकूलव्यापारः यः भवति तस्य इच्छाविशेषः, कदाचित् इच्छाविशेषः कदाचित् तस्य कृतिविशेषः भवति, सा भावना इत्युच्यते। उत्पद्यमानं सर्वमपि वस्तु अत्र भवितृपदेन व्यवहर्तुं शक्यते। भवितुः इत्युक्ते यत्किञ्चित् उत्पद्यते तस्य उत्पत्त्यनुकूलः। भवनानुकूलो नाम तस्य उत्पत्त्यनुकूलः यः भावकव्यापारविशेषः भवति। केवलम् उत्पद्यताम् इति इच्छा क्रियते चेत् उत्पत्तिर्न भवति, तदनुकूलः व्यापारः अपेक्षितः भवति। इदमत्र उत्पद्यताम् इति केवलं संकल्पमात्रं क्रियते, इच्छामात्रं जायते चेत् तस्य उत्पत्तिर्न भवति। उत्पत्त्यनुकूलः कश्चन व्यापारविशेषः अपेक्षितो भवति इति कृत्वा
उत्पत्त्यनुकूलः भावक व्यापार विशेषः यः भवति सः भावना इति उत्पद्यते। वस्तुनः उत्पत्तिः कदा भवति? वस्तुनः उत्पत्तिः तदा भवति यदा उत्पादकः कञ्चन व्यापारं करोति तदानीमेव। व्यापारं विना कस्यापि वस्तुनः उत्पत्तिः नैव दृष्टा। अतः एव तादृशः पदार्थः जायताम् इति इच्छया तदुत्पत्त्यर्थं यादृशं व्यापारं करोति यद्विना यन्न संभवति। अतः तादृश उत्पत्त्यनुकूलः व्यापार विशेषः अस्माभिः भावना इति कथ्यते। इदं लक्षणं भवितुर्भवनानुकूलो भावकव्यापार विशेषः इति यद् लक्षणं कृतम्, एतत् लक्षणम् उभाभ्यामपि अंशाभ्यां ये च भावने अभिधीयेते तयोः द्वयोरपि भावनयोः समन्वयः कर्तुं शक्यते। पचति इति एकम् उदाहरणं स्वीकुर्मः। लौकिकम् उदाहरणं चैत्रः पचति इति। पचति इत्यत्र विकृतिः जायते। विकृत्यनुकूल व्यापारः भवति धात्वर्थः। विकृत्यनुकूल व्यापारः भवति धात्वर्थः। विकृतिः उत्पद्यते पश्चात्। अत्र आख्यातार्थः भवति प्रयत्नः। वैयाकरणाः अन्यथा एव इमां सरणिं प्रतिपादयन्ति। तेषाम् अत्र प्रतिपादन सरणिः भिन्ना भवति। अग्रे कः क्लेशः मीमांसकानाम् अथवा वैयाकरणानां भेदः कः इति किञ्चित् प्रदर्श्यते। परन्तु इदानीं विकृत्यनुकूल व्यापारः भवति धात्वर्थः। तदनुकूला कृतिः भवति, तदनुकूला यत्नः भवति आख्यातार्थः। अतः विकृतिं प्रति अर्थात् पचति इत्यत्र धात्वर्थाद्यः अर्थः अभिधीयते। तदानीं नैके व्यापाराः अत्र सन्ति। नैके व्यापाराः सन्ति। अधिश्रयणात् अधश्रयणपर्यन्तं बहवः इति व्यापाराः तत्र भवन्ति। ते व्यापाराः सर्वेपि न प्रयत्नाः। ते व्यापाराः न भावना इति पदेन अत्र व्यवह्रियन्ते। यः व्यापार विशेषः भवति सः व्यापार विशेषः भावना इति कथ्यते। प्रयत्नः इति कथ्यते। कृतिः इति कथ्यते। एवं ओदनं पचति इत्यत्र उत्पत्त्यनुकूलाः ये व्यापाराः सन्ति तेषां मध्ये यः व्यापार विशेषः भवति सः व्यापार विशेषः भावना इति कथ्यते। सः व्यापार विशेषः अत्र आख्यातवाच्यः भवति। सा एव आर्थी भावना इति कथ्यते। एवं भवितुर्भवनानुकूलो भावक व्यापार विशेषः इति यल्लक्षणं भावनायाः प्रतिपादितं तस्याः भावनायाः पूर्वोक्तरूपेणैव द्वौ भेदौ अत्र स्वीक्रियेते। लिङ्त्वेन अंशेन अभिधीयमाना भावना भवति शाब्दी भावना। आख्यातत्वेन अंशेन अभिधीयमाना भवति आर्थी भावना इति। तत्र आदौ शाब्दी भावनाम् अवलोकयामः, पश्चात् आर्थी भावनायां
प्रस्तोष्यामः। शाब्दी भावना नाम का? तत्र पुरुष प्रवृत्त्यनुकूलः भावयितुर्व्यापारविशेषः शाब्दी भावना इति कथ्यते। पुरुष प्रवृत्त्यनुकूलः भावक व्यापार विशेषः। यथा लोकेपि अस्माभिः अवलोक्यते, अयमत्र प्रवर्तताम् इति इच्छया गुरुः शिष्यम् इत्थम् आदिशति, अत्र आगच्छ इति। अथवा अध्ययनं कुरुष्व, मत्शिष्यस्य अध्ययनरूप क्रियायां शिष्यं प्रवर्तयितु कामः गुरुः इत्थं वाक्यं प्रयुङ्क्ते अध्ययनं कुरुष्व इति। यदा एतत् वाक्यं शृणोति शिष्यः, अध्ययनं कर्तव्यम् इति आचार्येण चोदितः अहम् अध्ययनकर्मणि प्रवृत्तो भवामि इति आचार्यवाक्यं श्रुत्वा तत्कर्मणि प्रवर्तते शिष्यः। इदं लक्षणं शाब्दी भावनायाः यत् कृतं तदत्र समन्वयते। पुरुष प्रवृत्त्यनुकूल भावक व्यापार विशेषः। यद्यपि शिष्यस्य अध्ययने प्रवृत्तिः पूर्वं नास्ति, यदा अध्ययने अयं प्रवर्तताम् इति इच्छया एतादृशं वाक्यं प्रयुङ्क्ते गुरुः, तदानीं किं भवति, तस्य तत्र प्रवृत्तिर्भवति इति कृत्वा प्रवृत्त्यनुकूल व्यापारः जातः। प्रवृत्त्यनुकूल व्यापारः कस्मात् जातः? एतद् वाक्यं श्रुत्वा आचार्यचोदितोऽहम् अध्ययनं करोमि इति खलु प्रवर्तते सः। तस्मात् यस्य वाक्यं श्रुत्वा पुरुषस्य प्रवृत्तिर्जायते, तादृश पुरुष प्रवृत्त्यनुकूल भावक व्यापार विशेषः अध्ययनं कुरुष्व इति अस्ति इति कृत्वा, एतादृश वाक्ये अस्ति इति कृत्वा इयं भावना शाब्दी भावना इति व्यपदिश्यते। शाब्दी भावना इति किमर्थम् अयं व्यवहारः इति ग्रन्थकारः मीमांसा संप्रदायानुसारेण अस्माभिः चिन्तनीयं भवति। अतः यदा तादृशं वाक्यं श्रुत्वा सः प्रवर्तते, तद्वाक्यं प्रवर्तनावाक्यम् अथवा प्रवर्तना, तस्य अर्थः तत्र अभिधीयमानः अर्थः पुरुष प्रवृत्तिं जनयति इति कृत्वा प्रवर्तनात्मकं तत् इति वक्तुं शक्यते। अतएव इयं शाब्दी भावना, प्रवर्तना, प्रेरणा, विधिः, शाब्दी भावना इति बह्वीभिः संज्ञाभिः व्यवह्रियते। परन्तु सर्वेषामपि पदानां सर्वैरपि पदैः अभिधीयमानः अर्थस्तु अयमेव भवति। पुरुष प्रवृत्त्यनुकूलः भावक व्यापार विशेषः शाब्दी भावना। सा शाब्दी भावना अत्र लिङ्गत्वेन अंशेन अभिधीयते। तत् कथं? तादृशं सामर्थ्यं तस्य अंशस्य भवति। यदा लिङ्गः श्रवणं भवति, तदानीं पुरुषस्य प्रवृत्तिः लोके दृष्टा। तस्मादिदानीं वेदवाक्येष्वपि यजेत स्वर्गकामः इत्यादि वाक्येषु अस्माभिः समन्वेतुं शक्यते इति कृत्वा तादृश स्वर्गकामः यागं कुर्यादिति अर्थः यः अस्माभिः पूर्वं दृष्टः, इदानीं यागे पुरुषं प्रवर्तयति। तस्मात् इदं विधिघटितं पदम्। तस्मात् विधिघटितपदश्रवणात् इत्युक्ते लिङ्गत्वेन अंशेन
माम अत्र प्रवर्तयति तस्मात् स्वर्गकामः इमं यागं कुर्यात् इत्यर्थः तेन स्वीकृतः भवति, अनुगृहीतः भवति। तस्मात् इदानीं यागे पुरुषस्य प्रवृत्तिर्जायते। सा प्रवृत्तिः कथं भवति? लिङ्गश्रवणात्। यदा लिङ्गः श्रवणं भवति तदानीमेव भवति इति कृत्वा यागफलयोः साध्यसाधनभावः उपपन्नः भवति। तर्हि इदम् अस्माभिः भावनायाः लक्षणम् इति अवगतम्। यदा अस्माभिः अस्याः स्वरूपं चिन्त्यते, भावयेदिति भावनायाः स्वरूपं भवितुर्भवनानुकूलः भावकव्यापारविशेषः इति लक्षणं तस्याः स्वरूपं भावयेदिति। यदा भावयेदिति पदम् अस्माभिः श्रूयते तदानीं तत्र आकाङ्क्षाः जायन्ते। तस्मादेव उच्यते इयं भावना अंशत्रयोपेता भवति इति। यत्र क्वापि भवतु सा लिङ्गत्वेन अंशेन अभिधीयमाना शाब्दी भावना वा भवतु, आख्यातत्वेन अभिधीयमाना आर्थी भावना वा भवतु, सर्वदा भावना अंशत्रयोपेता एव भवति। किं तत् अंशत्रयम्? साध्यं साधनम् इति कर्तव्यताञ्च इति। आदौ शब्दभावनायाः अंशत्रयस्य अथवा अंशत्रयेण शब्दभावनायाः सम्बन्धः कथं भवति इति अवलोकयामः। यदा विधिप्रत्ययः श्रूयते विधेरयं स्वभावः पुरुषं प्रवर्तयति। कदाचित् विधि पुरुषं प्रवर्तयति, कदाचित् न प्रवर्तयति इति नास्ति, नियमेन प्रतीयते। यदा आचार्यवाक्यं शृणोति शिष्यः, गुरोर्वाक्यं शृणोति शिष्यः, मत्प्रवृत्त्यनुकूल व्यापारवान् अयम् इति नियमेन प्रतीतेः इत्युच्यते। तस्मादेव अस्माभिः यत्र विधिवाक्यं श्रुतं तत्र पुरुषस्य प्रवृत्तिः अवश्यं भवति, अवश्यं भवेदेव इति नियमः अस्ति इति कृत्वा विश्वजिदादिषु, विश्वजिन्नामकः कश्चन यागः पूर्वमपि अस्माभिः श्रुतः, तस्मिन् यागे विश्वजिता यजेत इति विधिप्रत्ययः श्रूयते, परन्तु फलवाक्यं न श्रूयते। फलवाक्यस्य अश्रवणात् पुरुषस्य प्रवृत्तिर्न भवेत्। इदं वाक्यम् अप्रमाणं स्यात्, वाक्यस्य अप्रामाण्यं जायेत इति अस्माभिः पुरुषप्रवृत्तिसिद्ध्यर्थं विश्वजिदादीनां फलं कल्पितम्। किमर्थं? यदा विधि श्रूयते प्रवृत्तिस्तु अवश्यं भवेत्, मत्प्रवृत्त्यनुकूल व्यापारवानयम् इति नियमेन लोके यथा प्रतीयते, तद्वद् वेदवाक्यानि श्रुत्वा पुरुषप्रवृत्तिः यदि न स्यात्, वाक्यमिदम् अप्रमाणं स्यात्, वेदवाक्यस्य अप्रामाण्यशङ्का जागर्ति इति कृत्वा नियमेन विधि वाक्यश्रवणानन्तरं, विधिप्रत्ययश्रवणानन्तरं पुरुषस्य प्रवृत्तिर्भवति इति अभ्युपगन्तव्यम्। तस्मात् एतादृशी या भावना, लिङ्गत्वेन अंशेन अभिधीयमाना या भावना अर्थी भावना इति व्यपदिश्यते, सा अंशत्रयोपेता भवति। किं भावयेत्, केन भावयेत्, कथं भावयेत् इति। साध्याकांक्षा, साधनाकांक्षा, इति कर्तव्यताकांक्षा इति। तत्र किं भावयेदिति साध्याकांक्षायां अंशत्रयोपेता आर्थी भावना शब्दभावनायां साध्यत्वेन अन्वेति। शाब्दी भावना प्रवर्तना इत्यपि च कथ्यते, आर्थी भावना प्रवृत्तिः इत्यपि च कथ्यते। प्रवर्तनया प्रवृत्तिं भावयेदित्यर्थः। अतः
शब्दभावनायाः साध्यं भवति आर्थी भावना, परन्तु सा आर्थी भावना अंशत्रयोपेता स्यात्। तस्मादेव उच्यते शब्दभावनायाः साध्याकांक्षायाम् अंशत्रयोपेता आर्थी भावना अन्वेति। शब्दभावनायाः साध्यं भवति आर्थी भावना इत्यत्र विनिगमकं किं प्रमाणम्? तत्र समाधानं प्रमाणमुच्यते समानाभिधानश्रुतिः प्रमाणम्। कथं समानाभिधानश्रुतिः प्रमाणम्? यदा अस्माभिः श्रुतिः निरूप्यते, श्रुतिर्नाम वाचकः शब्दः, अत्र पारिभाषिकः। श्रुतिस्त्री वेद आम्नायः इति कोशकारेण प्रतिपादितः अर्थः वेदः इत्यस्मिन् अर्थे श्रुतिशब्दः प्रयुज्यते, प्रयुज्यता नाम। परन्तु समानाभिधानश्रुतिः इति यदा अस्माभिः प्रमाणं प्रदर्श्यते तदानीं तत्र श्रुतिः नाम वाचकः शब्दः। सः किं प्रदर्शयति, किं वाचयति, अथवा कस्य द्योतकः, कस्य बोधकः सः वाचकः शब्दः इति चेत् इदानीं समानाविधानश्रुतिः इति यत् प्रमाणम् अस्माभिः प्रदर्शितं, सा समानाभिधानश्रुतिः इत्थमस्ति। यजि धातुः तत्प्रत्ययः इति यद् अंशद्वयम् अस्माभिरवलोकितं, प्रत्यये इति अंशद्वयम् आख्यातत्वं लिङ्त्वं च इति यद्धर्मद्वयं तत्र दृष्टम्, एतद्धर्मद्वयमपि एकस्मादेव पदात् अस्माभिर्ज्ञातम्, अस्माभिर्गृहीतम्, अस्माभिर्दृष्टम्। एकस्मादेव पदात् द्वयोरपि, एकस्मादेव पदान् नाम त इति पदं, तस्मादेव एतद्धर्मद्वयम् अपि अभिधीयते इति कृत्वा द्वयोः आख्यातत्वलिङ्गयोः अविधानं यस्मात् तत्प्रत्ययात् तस्मात् तत्प्रत्ययः समानाभिधानश्रुत्या द्वयोरपि बोधकः भवति इति कृत्वा अत्यन्तं सन्निहितं भवति। शब्दभावनायाः साध्यत्वेन अत्यन्तं सन्निहिता भवति आर्थी भावना इति कृत्वा समानाभिधानश्रुतिरूपप्रमाणेन तामेव गृह्णाति साध्यत्वेन शाब्दी भावना। तस्मात् अंशत्रयोपेता आर्थी भावना शब्दभावनायां साध्यत्वेन अन्वेति। तर्हि समानाभिधानश्रुत्या शब्दभावनायाः साध्यत्वेन अन्वयः अर्थभावनायाः इत्युक्तं, समानाभिधानश्रुतिः तत्र प्रमाणं प्रदर्शितं, समानाभिधानश्रुत्या संख्यादीनामपि तत्र बोधः अस्ति, संख्यां कुतो न गृह्णाति साध्यत्वेन इति आशंका भवति। यथा तत्प्रत्ययेन शाब्दी भावना अभिधीयते, तेनैव आर्थी भावना अभिधीयते, संख्यादीनामपि बोधः तेनैव भवति। यदि धातुना तो प्रकृत्यंशेन संख्यायाः बोधस्तु न भवति, प्रत्यार्थेनैव खलु संख्यापि अभिधीयते। तस्मात् संख्यायाः कुतो नास्ति साध्यत्वेन अन्वयः इति जिज्ञासायां तत्र समाधानं, संख्यादीनां यद्यपि एकप्रत्ययगम्यत्वेपि अयोग्यत्वात् योग्यता अपेक्षिता भवति। यदा अन्वयः उच्यते तदानीं योग्यता अपि तत्र एकं प्रमाणं भवति। आकांक्षा, योग्यता, सन्निधिः इति। सन्निधिः अस्ति, समानाभिधानश्रुत्या सन्निधिः अस्ति चेदपि योग्यतायाः अभावात् संख्यादीनां भावनायां साध्यत्वेन अन्वयः वक्तुं न शक्यते। तस्मात् किं गृह्णाति, सा अंशत्रयोपेताम् आर्थी भावनामेव गृह्णाति। तस्मात् इदानीं किं भावयेत् इति साध्याकांक्षायां शब्दभावनायाः साध्यं भवति अंशत्रयोपेता आर्थी भावना। तस्मात् आर्थी भावना इदानीं साध्यत्वेन अन्विता। द्वितीया आकांक्षा भवति करणाकांक्षा।
अत्र यथा तत्प्रत्ययः लिङ्त्वम् अपि तत्र श्रुतम्। लिङ्त्वेन कः अर्थः विधीयते इति तु अस्माभिः ज्ञायते। तादृश लिङ्त्वेन अविधीयमानः यः अर्थः तस्य करणत्वेन अन्वयः। लिङ्त्वस्य अत्र करणत्वेन अन्वयः। यतोहि तत् श्रवणेनैव खलु पुरुषस्य प्रवृत्तिर्भवति, नो चेत् न भवति। तस्मात् लिङ्त्वस्य अत्र करणत्वेन अन्वयः। लिङ्गादिज्ञानं तादृश ज्ञानस्य करणत्वेन अन्वयः ततः भवति यदि तादृशस्य श्रवणं न स्यात् तस्य पुरुषस्य प्रवृत्तिरपि न स्यात्। तस्मात् लिङ्गादिज्ञानस्य करणत्वेन अन्वयः। अत्र इदम् एकम् अवधेयमस्ति। इतरेषु दर्शनेषु यथा करणत्वं प्रतिपादितं तथा अत्र न प्रतिपाद्यते। भावना भाव्य निर्वर्तकत्वं करणत्वम् इति एतत् शास्त्रस्य करणत्वं। भावनया यद् भाव्यम्, इदानीं शब्दभावनया यद् भाव्यम् आर्थी भावना तन्निर्वर्तयति लिङ्गादिज्ञानम् इति कृत्वा लिङ्गादिज्ञानस्य करणत्वेन अन्वयः उपपद्यते। एवं तृतीयाकाङ्क्षा भवति। समयः सन्निहितः, बहवः विषयाः वस्तुतः वक्तव्याः। इति कर्तव्यतात्वेन कथं भावेत् इत्याकाङ्क्षायां प्राशस्त्यज्ञानम् इति कर्तव्यतात्वेन अन्वेति। वस्तुतः विधिसन्निधौ कानिचन तादृशानि वाक्यानि श्रूयन्ते ते स्वार्थे अर्थं प्रतिपादयितुम् असमर्थाः सन्तः किञ्चित् तादृशम् अपेक्षन्ते येन सह एकवाक्यता भवेत्। अर्थवादाः स्वार्थे प्रयोजनम् अलभमानाः नष्टाश्वदग्धरथन्यायेन विधिना एकवाक्यताम् आपन्नाः सन्तः भावनायाम् अन्वयं प्राप्नुवन्ति इति कृत्वा अर्थवादानामपि प्रामाण्यं निरूप्यते। तादृशाः अर्थवादाः प्राशस्त्य जननद्वारा विधेयस्य प्राशस्त्यं प्रतिपादयन्ति इति कृत्वा इति कर्तव्यतात्वेन अन्वयं प्राप्नुवन्ति। एवं शब्दभावनायाः साध्यं भवति आर्थीभावना, लिङ्गादिज्ञानं भवति करणम्, अर्थवादज्ञाप्य प्राशस्त्यज्ञानं भवति इति कर्तव्यता इति कृत्वा अंशत्रयोपेता इयं भावना लिङ्त्वेन अंशेन अभिधीयते। द्वितीया भावना भवति। अस्माभिः भावनायाः भेदद्वयं धर्मद्वयं च दृष्टं, धर्मद्वयात् भेदद्वयं या च आख्यातत्वेन अंशेन अभिधीयते सा आर्थी भावना। प्रयोजन इच्छाजनित क्रिया विषय व्यापारः आर्थी भावना इत्युच्यते। प्रयोजन इच्छाजनित क्रिया विषय व्यापारः इयमेव मुख्यविशेष्या इति अर्वाचीनमीमांसकैः स्वीक्रियते। भावप्रधानमाख्यातम् अथवा प्रकृतिप्रत्ययो प्रत्यार्थं साब्रूतः तयोस्तु प्रत्यार्थः प्राधान्येन इत्यादिषु इयं भावना दशलकार सामान्या इति कृत्वा अस्याः मुख्यविशेष्यत्वं प्रतिपादयन्ति। तर्हि इयम् अपि अंशत्रयम् अपेक्षते। साध्यं साधनम् इति कर्तव्यताञ्च। प्रयोजन इच्छा विषय इच्छाजनित क्रिया विषय व्यापारः इयम् आर्थी भावना। प्रवृत्तिः, यत्नः, फलभावना, अर्थभावना इति कृतिः इति नाना संज्ञाभिः व्यवह्रियते। विभिन्नाभिः संज्ञाभिः अस्याः अपि संकीर्तनं वर्तते। अस्याः अपि अंशत्रयं वर्तते। साध्यं साधनम् इति कर्तव्यताञ्च इति। अत्र साध्याकाङ्क्षायां स्वर्गादि इष्टं साध्यत्वेन अन्वयं प्राप्नोति। इष्टं भावयेदित्यर्थः।
तदिष्टं केन भावयेत् इति जिज्ञासायां समानपदश्रुत्या धात्वर्थस्य अत्र करणत्वेन अन्वयः। अस्माभिः उपक्रमे सोमेन यजेत इत्यत्र तस्यां भावनायां स्वर्गादि साध्यत्वेन अन्वेति, यागादीनां साधनत्वेन अन्वयः, एवं प्रयागादीनाम् इतिकृततात्वेन अन्वयः इति यद् उपक्रान्तम् इदानीं तत्रैव आगच्छामि। यजेत स्वर्गकामः इत्यादिषु स्वर्गं भावयेत् इति यदा अस्माभिरुच्यते तदानीं साध्यत्वेन स्वर्गस्य अन्वयः सिद्धः। साधनत्वेन इदानीं धात्वर्थस्य करणत्वेन अन्वयः। तत्र प्रमाणं यदा धात्वर्थस्य करणत्वेन अन्वयः अस्माभिरुच्यते तत्र श्रुतिया न श्रूयते, तृतीया न श्रूयते। यागेन स्वर्गं भावयेदिति अस्माभिः श्रुतिः इत्युक्ते तृतीयावाचकः शब्दः कल्प्यते अस्माभिः, परन्तु यदा सोमेन यजेत इति अस्माभिः स्वीक्रियते, सोमेन इत्यत्र तृतीयायाः सिद्धत्वात् सिद्धं साध्याय उपदिश्यते इति न्यायेन सिद्धस्य सोमस्यैव फलकरणत्वम् इष्टम्, असिद्धस्य धात्वर्थस्य फलकरणत्वं न उपपद्यते इति भावार्थाधिकरणस्य आरम्भः अस्माभिः आदावेव प्रदर्शितः। तदानीं समाधानमुच्यते भावार्थाधिकरणम् एतदर्थमेव प्रयुक्तं धात्वर्थस्य फलभावनायां करणत्वेनैव अन्वयः, तत्र प्रमाणं भवति समानपदश्रुतिः। समानपदश्रुतिः समानाभिधानश्रुतिः अनयोः को भेदः इति विचार्यमाणे एकस्मादेव पदात् द्वयोरपि अभिधानं भवति चेत् तदानीं समानाभिधानश्रुतिः इति कथ्यते। एकस्मात् पदात् द्वयोरभिधानं नास्ति, परन्तु समानपदात् द्वयोः अभिधानं भवति तदानीम् उच्यते समानपदश्रुतिः इति। यजेत इत्यत्र समानपदश्रुतिरस्ति। एकस्मिन्नेव पदे भावना अपि अभिधीयते, तस्मिन्नेव पदे अथवा तस्मादेव पदात् धात्वर्थः यागः अपि उपतिष्ठते। तस्मादिदानीं समानपदोपात्तः भवति भावनायाः धात्वर्थः, भावनया सह यदा अस्माभिः अन्वयविचारः क्रियते, पदार्थस्य अन्वयः विविच्यते, तदानीं समानपदोपात्तः भवति धात्वर्थः, भिन्नपदोपात्तः भवति सोमः। समानपदोपात्तस्य धात्वर्थस्य शीघ्रोपस्थितिः भवति इति कृत्वा आकांक्षायाः शान्तत्वात् आकांक्षायां शान्तायां सत्यां भिन्नपदोपात्तस्य सोमस्य अन्वयस्य आकांक्षा एव न भवति इति कृत्वा समानपदोपात्तस्य धात्वर्थस्यैव करणत्वेन अन्वयः इति फलभावनायां धात्वर्थस्य करणत्वेन अन्वयः। इत्थं यदा साध्यं स्वर्गादि इष्टं साधनं धात्वर्थस्य यागस्य उच्यते। धात्वर्थः यः कोऽपि भवति, यागः, होमः, दानं यत्किमपि भवितुमर्हति, परन्तु सः धात्वर्थ एव स्यात्। करणत्वं धात्वर्थस्यैव। तादृशं करणत्वम् अत्र समानपदश्रुत्या अभीतमिति हेतोः समानपदश्रुतिः प्रबलं प्रमाणं भवति। तस्मात् साध्यत्वेन धात्वर्थस्यैव अन्वयः। तृतीयाकांक्षा भवति इति कर्तव्यताकांक्षा। इति कर्तव्यताकांक्षायाम् अत्र प्रयाजादयः ये च अङ्गयागाः तेषाम् इति कर्तव्यतात्वेन अन्वयः उच्यते। प्रयाजादयः भवन्ति समिधो यजति, तनूनपातं यजति इत्यादयः यागाः। तेषां पृथक् फलं तु न श्रुतं। तस्मात्
फलवत्सन्निधौ अफलं तदंगं भवति इति न्यायेन दर्शपूर्णमासांगत्वं तेषां वक्तव्यम्। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति वाक्यं स्वीकृत्य यदा अस्माभिः भावनायाः समन्वयः क्रियते, दर्शपूर्णमासयागेन स्वर्गं भावयेत्। प्रयाजादिभिः उपकृताभ्यां दर्शपूर्णमासाभ्यां स्वर्गं भावयेत् इति वाक्यार्थः। साध्यं साधनम् इति कर्तव्यता इति त्रयाणामपि अपेक्षितानाम् अंशानां भावनायाम् अन्वयः भवति। इयमेव भावना मुख्यविशेष्या। अत एव भावार्थाधिकरणे सोमेन इत्यादिषु भिन्नपदोपात्तस्य सत्वात् शीघ्रोपस्थितिः समानपदोपात्तस्यैव भवति इति कृत्वा धात्वर्थस्यैव करणत्वेन वक्तव्यः। तत्र प्रमाणं समानाभिधानश्रुतिः इति समाहितम्। इतः परं यदा भावनायां धात्वर्थस्य करणत्वेन अन्वयः इति मीमांसकैः प्रतिपादितं, तदानीं वैयाकरणास्तत्र विवदन्ते। इदानीं यदा भावनायां धात्वर्थस्य करणत्वेन अन्वयः उच्यते, तदानीं धात्वर्थात् अतिरिक्ता भावना इति आगतम्। परन्तु वैयाकरणाः धात्वर्थस्यैव भावनायाः धात्वर्थादेव भावना अभिधीयते इति ते अंगीकुर्वन्ति। अस्मिन् पक्षे अस्मिन् विषये बहवः पक्षाः अस्माभिः तत्र अवलोक्यन्ते। विशिष्य भावार्थाधिकरणे 5-6 पक्षाः तत्र निरूपिताः। ये च विषयाः अत्यन्तं गभीराः महान्तः भवन्ति। यथासमम् अग्रे पठिष्यामः। तत्र प्राचीननैयायिकाः, मंडनमिश्राः, अर्वाचीननैयायिकाः, एवं वैयाकरणाः, पार्थसारथिमिश्राः, एवं खण्डदेवाचार्याः इति 6 पक्षाः तत्र प्रदर्शिताः। अग्रिमः पक्षः पूर्वपक्षं प्रत्याख्याय स्वमतं स्थापयति। परन्तु मीमांसा ग्रन्थेषु खण्डदेवाचार्यः आख्यातवाच्या भावना सा प्रत्ययार्थः फलावच्छिन्नो व्यापारः धात्वर्थः, फलावच्छिन्नो व्यापारः धात्वर्थः, तदनुकूला कृतिः प्रत्ययार्थः इति धात्वर्थात् अतिरिक्तामेव कृतिम् अर्थात् प्रत्ययार्थमेव भावनां ब्रूते। तस्यामेव भावनायाम् इतरेषां सर्वेषामपि अन्वयः वक्तुं शक्यते। एकेनैव कार्यकारण भावेन इति लाघवं सिद्ध्यति इति कृत्वा भावना मुख्यविशेष्यक शाब्दबोधः मीमांसकानां तत्र भावप्रधानमाख्यातम् इति यास्कस्मृतिरपि प्रमाणम् इति एतावदेव कथयन् पुनः मत्कृते अवकाशं परिकल्प्य इदं शास्त्रतत्त्वं भवतां पुरः उपस्थापयितुं महान् मे अवसरः कल्पितः। गंगानाथ झा परिसरस्य निदेशकवर्यैः, आचार्यैः, त्रिपाठी महाभागैः तेभ्यः भूयो भूयः प्रणामाः, धन्यवादाश्च। एतावत्पर्यन्तं ये च शोधच्छात्राः, शोधविद्वांसः इमं विषयम् आकर्णितवन्तः, तेभ्यः सर्वेभ्यः धन्यवादान् आविष्कृत्य अत्रैव विस्तराद् विरमामि। धन्यवादाः।